गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामियोपव्यये श्रियम्। इदं गन्धानुलेपनं श्रीखण्डचन्दनानुलेपनं समर्पयामि। साङ्ग सायुध स्वदां स्वपरिवार श्रीन्द्राय नमः। सच्यै नमः। सिन्दूरम् ॐ सिन्धोरिव प्रात्वने सुघनासो तात प्रवीयः पतयन्ति जह्वाः घृतस्य धारा अरुको न पाजी काष्ठा भिन्दन्नूर्मिभिः फिन्वमानः। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं सुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। इदं सिन्दूराभरणं समर्पयामि। सांसारि स्वदां स्वपरिवार श्रीन्द्राय नमः। सत्यै नमः। ॐ कुङ्कुमं कामना दिव्यं कामनी कामसम्भवं कुङ्कुमेनार्चितो देव गृहाण परमेश्वरा। इदं कुङ्कुमाभरणं समर्पयामि। सांसारि स्वदां स्वपरिवार श्रीन्द्राय नमः। सख्यै नमः। अक्षतम् ॐ अक्षन्नमि मदन्तश्यामप्रिया अधूखत हस्तोघत स्वभानवो विप्राणविष्ठयामति जो जान्वेन्द्र ते हरि। अलङ्कारनाथे अक्षतां समर्पयामि। सांसारिक स्वभां स्वपरिवार।